ഓം നമോ നാരായണായ. ശ്രീ രംഗനാഥ അഷ്ടോത്തര സതനാമ സ്തോത്രം. അസ്യ ശ്രീ രംഗനാഥ അഷ്ടോത്തര സതനാമ സ്തോത്ര മഹാമന്ത്രസ്യ വേദവ്യാസോ ഭഗവാൻ ഋഷികി അനുഷ്ഠുപ് ഛന്ദഃ ഭഗവാൻ ശ്രീ മഹാവിഷ്ണുർ देवता श्रीरंगसायिति बीजं श्रीकांत इति शक्तिः श्रीप्रद इति कीलकं मम समस्त भावनासार्थे श्री रंगराज प्रसाद सिद्ध्यर्थे जपे विनियोगः. धौम्य उवाच श्रीरंगसायि श्रीकांत श्रीप्रद श्रीधवत्सलः अनंतो माधवो जेता जगन्नाथो जगद्गुरुः सुरवर्य सुराराध्य सुरराजानुज प्रभुः हरिर्हतारिर्विश्वेश शाश्वत संपुरव्ययः भक्तार्ति पंकजो वाग्मी वीरो विख्यात कीर्तिमान भास्कर शास्त्रदत्वज्यो दैत्य शास्तामरेश्वरः नारायणो नरहरिर्नि रजाक्षो नरप्रियः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्मांगो ब्रह्मभूषितः कृष्णकृतज्ञो गोविंदो ऋषिकेशो घनासनः विष्णुर्जिष्णुर्जिताराधि संज्ञनप्रिय ईश्वरः त्रिविक्रमस्त्रिलोकेश तयर्दस्त्रिगुणात्मकः कागुस्थ कमलाकान्त कालियोरकमर्दनः कालाम्बुदश्यामलाङ्क केशव क्लेशानसनः केशिप्रभञ्जनः कान्तो नन्दसुनुररिन्दमः रुक्मिणीवल्लभ शौरीर्बलभद्रो बलानुजः दामोदरो ऋषिकेशो वामनो मधुसूदनः भूतपुण्यजनत्वंसी पुण्यश्लोक शिखामणिः आदिमूर्तिर्दयामूर्ति शान्तमूर्तिरमूर्तिमान् परब्रह्म परन्धाम भावन भवनो विभुः चन्तर सन्तो मयो राम संसारां पुदिधारः आदिदेयोच्युतो भानो शङ्कर शिव ऊर्जितः महेश्वरो महायोगी महाशक्तिर्महत्प्रियः दुर्जनध्वंसकोशे शसज्जो भास्तबलं भक्षीन्द्रवाहोनो शोभ्य श्राब्दि शयनो विदुः जनार्दनो जगति दुर्जितमन् मदविग्रह चक्रपाणि शङ्खधारी सार्ङ्गी खड्गी गदाधरः एवं विष्णोः नाम्नामष्टोत्तरमिहेरितं सोऽस्त्राणामुत्तमं गुह्यं नाम रत्नस्तवाभितं सर्वथा सर्वरोगघ्नं चिञ्चिदार्धफलप्रदं द्वं सुशीघ्रं महाराज कच्चरंगस्थलं शुभं स्थानात् वा तुलार्के कावेर्यां महात्म्य श्रवणं गुरुः कवास्व वस्त्रधान्यान् भूमिकन्या प्रदोभवः द्वादश्यां भायसान्नेन सहस्रं दश भोजय नामरत्नस्तवाक्येन विष्णोर षडधेसन स स्तुत्वा श्रीरङ्गनाथं त्वमभीष्ट बलमाप्नुहि
इति तुला कावेरि महात्म्ये सन्तनं प्रति दौम्योपदिष्ट श्रीरङ्गनाथोष्टात्र सदनाम स्तोत्रं सम्पूर्णम्। ॐ नमो नारायणाय।